रक्षणाय बद्धपरिकरा वयं संस्कृते प्रवर्धनाय दृढनिधिर्भवेदिदम् संस्कृतस्य रक्षणाय बद्धपरिकरा वयं संस्कृते प्रवर्धनाय दृढनिधिर्भवेदिदम्। सर्वेभ्यो नमो नमः। सिंहपुर संस्कृत भारत्याः संस्कृतोत्सवे सर्वेषां हार्दिक स्वागतम्। अद्यतन कार्यक्रमस्य आरम्भं ध्येयमन्त्रेण कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य
संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अस्माकम् अग्रिमकार्यक्रमः सिंहपुरसंस्कृतभारत्याः बालकेन्द्रछात्राणां मनोरञ्जनकार्यक्रमः। प्रथमं कुमारी रश्मिका एकं सुभाषितं श्रावयति। अनन्तरं रामस्य हस्ते कोदण्डम् इति एकं गीतं कुमारी रुक्मिणी गायति। बालकेन्द्रस्य शिक्षकः शेषगिरिमहोदयः, शिक्षिकाः कविता भगिनी, प्रीता भगिनी, मानसा भगिनी च। पश्यामः बालकेन्द्रछात्राणां कार्यक्रमम्। हरि ओम्। अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। Sri Rama tells Lakshmana, "Hey Lakshmana, even if Lanka is very rich, it does not attract me because mother and motherland are greater than heaven." This phrase, Janani Janma Bhumischa Swargadapi Gariyasi, is also the national motto of the country Nepal. Dhanyavadah. Ramasya haste kodandam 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 Ramasya haste kodandam kodandam chapam Ramasya haste kodandam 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 Ramasya haste kodandam kodandam chapam Vishnuh haste shangam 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 Vishnuh haste shangam shangam chapam Vishnuh haste shangam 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 Vishnuh haste shangam shangam chapam Shivasya haste pinakam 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 Shivasya haste pinakam pinakam chapam Shivasya haste pinakam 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 Shivasya haste pinakam pinakam chapam Patasya haste gandivam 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 Patasya haste gandivam gandivam chapam Patasya haste gandivam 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 Patasya haste gandivam gandivam chapam Harehe haste sudarshanam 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 Harehe haste sudarshanam sudarshanam chakram Harehe haste sudarshanam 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 Harehe haste sudarshanam sudarshanam chakram Krishnasya haste panchajanyam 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 Krishnasya haste panchajanyam panchajanyam shankam Krishnasya haste panchajanyam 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 Krishnasya haste panchajanyam panchajanyam shankam जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। सत्यमेव, सम्यक् उक्तवती कुमारी रश्मिका। धन्यवादः। रामस्य हस्ते कोदण्डम् उत्तमं मधुरं गानं। सम्यक् कुमारी रुक्मिणी, धन्यवादः। कालिदासः कः? सः किमर्थं महाकविः इति ख्यातः? किमर्थं तस्य काव्यानि प्रसिद्धानि? अस्माकम् अग्रिमकार्यक्रमः कालिदासस्य वैशिष्ट्यम्। अस्य कार्यक्रमस्य लेखकः श्रीधरः महोदयः। प्रदर्शयितुम् आगच्छति निर्देश भरद्वाज राजमहोदयः।
कालिदासस्य विशिष्टता। सर्वे कालिदासं जानन्ति। सः अनेकानि काव्यानि च रूपकानि समूहं दत्तवान्। तानि कुमारसम्भवं च अभिज्ञानशाकुन्तलं बहु प्रसिद्धौ रूपके स्तः। कालिदासः चन्द्रगुप्तद्वितीयराज्यकाले अवसन्। कालिदासस्य काले अनेकानि कवयः आसन्। ते अपि प्रसिद्धाः काव्यानि रचितवन्तः। परन्तु कालिदासस्य लेखनीं किञ्चित् अपूर्व आकर्षणम् अभवत्। अतः महासुभाषितसङ्ग्रहपुस्तके इति उक्तवन्तः। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डिना पदलालित्यं माघे सन्ति त्रयो गुणाः। कानिचित् काव्येषु कालिदासस्य उपमा भारवस्य श्लोकार्थं दण्डेः पदव्याकरणं च अद्वितीय अभवन्। दण्डी अपि जनान् मध्ये प्रसिद्धः अभवत्। तेन अपि अनेकानि काव्यानि रचितः। यद्यपि तस्य काव्यानि सर्वान् अलोभयन्तः, जनैः कालिदासम् एव महाकविनाम्ना सम्बोधितवन्तः। एतत् कारणं ज्ञातुं दण्डिः अजिज्ञासत। भवभूति नाम्ना एकः अन्यपण्डितः अभवत्। उत्तररामायणं, मालतीमाधवं, महावीरचरितं च तेन एव रचितः। दण्डिकालिदासौ उभौ भवभूतिम् अभिवन्देते स्म। अतः दण्डी तस्य आशङ्कां स्पष्टीकर्तुं भवभूतिम् अजरत्। भवभूतिः दण्डिकालिदासौ चर्चयितुं तस्य गृहं प्रेषितवान्। कानिचित् दिनान् पश्चात् दण्डिकालिदासौ भवभूतिं गृहं गतवन्तौ। परन्तु तत्समयं भवभूति गृहे नास्ति। भवभूतेः 8-वर्षीयपौत्री गृहस्य पुरतः तस्याः सखिया सह क्रीडितवती। बालिका दिव्या चतुरौ अलोकत। तौ बालिकां भवभूतिं प्रति अपृच्छताम्। बालिका उक्तवान्, तौ दण्डिकालिदासमहोदयौ खलु? मम पितामहः निवेदयितवान्। मम पितामहः राजानं दृष्टुं गतवान्। शीघ्रमेव प्रत्यागच्छतु। पितामहः भवन्तौ तिष्ठितुम् उक्तवान्। गृहे विश्रामं कुर्वताम्। अहं पातुं जलम् आनयामि। द्वौ गृहस्य पुरतः सङ्गामञ्चकौ सम्मुखीनः उपविशतवतौ। बालिका जलम् आनीय भवन्तौ दत्तवती। अतिथिसत्काररूपेण बालिका कालिदासम् अपृच्छत्, भवन्तम् अन्य किमपि अपेक्षते वा? कालिदासः उक्तवान्, पत्राणि स्वर्णवर्णानि कर्णाभ्यामन्तः लोचने। बालिका हसितुं तस्याः शिरम् अचालयत्। तत्पश्चात् सा दण्डीम् एव प्रश्नम् अपृच्छत्। दण्डी उक्तवान्, चूर्णम् आनीयताम् पूर्णचन्द्रमुखनिबानने। बालिका पुनः हसितुं तानि आनयितुं गृहान्ते अगच्छत्। तन्मध्ये भवभूति पृष्ठद्वारात् गृहे प्रवेशितवान्। तस्य पौत्रीं काञ्चित् वस्तूनि वहितुं दृष्ट्वा अपृच्छत्, भवन्तौ कौ? भवती द्वौ किं ददाति? बालिका उन्नतः अवदत्, अहं महाकविं कालिदासं च पण्डितं दण्डीम् इदानीं दत्तुं गमिष्यामि। भवभूति अपृच्छत्, तां न अवगच्छामि, व्याख्यायतु। बालिका अवदत्, अन्य किञ्चित् अपेक्षते वा इति द्वौ पृष्टवती। कालिदासमहोदयः पत्राणि स्वर्णवर्णानि कर्णाभ्यामन्तः लोचने इति उत्तरयितवान्। दण्डीमहोदयः चूर्णम् आनीयताम् पूर्णचन्द्रमुखनिबानने इति उत्तरयितवान्। कालिदासमहोदयस्य वाक्ये क्रियापदं न दृष्टवती। प्रायः वाक्ये च श्लोके क्रियापदस्य चादीनं महाकवेः वैशिष्ट्यमिति भवान् एव बोधितवान् खलु? अतः एव कालिदासमहोदयं महाकविं समबोधयामि। दण्डीमहोदयस्य वाक्ये अपि एकं रसवत्तां दृष्टवती। अतः दण्डीमहोदयं
पण्डितं समबोधयामि। दण्डिकालिदासौ बहिष्टात् बालिकायाः व्याख्यानम् अश्रूयताम्। तौ उभौ तूष्णीभ्यां प्रत्यागन्तौ। दण्डेः आशङ्कामपि प्रत्युक्तः। भवभूतिः अपि तस्य पौत्रीं बुद्धिं दृष्ट्वा गर्वः अनुभूतवान्। धन्यवादः। अतिरुचिकरविषयः। धन्यवादः श्रीधर महोदयः, निर्देश भरद्वाज राजमहोदयः च। अस्माकम् अग्रिमकार्यक्रमः कुमारसम्भवम् इति महाकाव्यस्य विषये अस्ति। कुमारसम्भवं पञ्चमहाकाव्येषु एकं महाकाव्यम् अस्ति। कुमारस्य अथवा कार्तिकेयस्य जननस्य कथा अस्ति कुमारसम्भवम्। महाकवि कालिदासेन विरचितं कुमारसम्भवं महाकाव्यस्य विषये SBS छात्राः प्रदर्शनं कुर्वन्ति। अस्य कार्यक्रमस्य निर्देशिका श्रीमती अनुचन्द्रन् भगिनी। आगच्छन्तु, पश्यामः SBS छात्राणां प्रदर्शनम्। नमस्सर्वेभ्यः। कुमारसम्भवं नाम महाकाव्यं महाकविना कालिदासेन विरचितं। लोकत्रयं पीडयन्तं तारकासुरस्य वधाय षण्मुखस्य जननमेव काव्यस्य कथा। परन्तु महाकाव्यस्य एकं भागं स्वीकृत्य नाटकरूपेण इदानीं दर्शयामः। अस्तु, जनानां पीडा तारकासुरेण कथं कृतं स्यात् इति प्रह्लादादिचरितेभ्यः ऊहितुं शक्नुमः। परन्तु देवानां पीडनं कथम् इति चिन्तयन्ति खलु सर्वे। सर्वे देवाः स्वकार्यं स्वधर्मम् अनुसरन्ति एव। यथा सूर्यः प्रतिदिनं प्रातःकाले सः उदेति, सायङ्काले अस्तङ्गच्छति। तन्मध्ये तपनमेव तस्य स्वधर्मः। परन्तु तारकासुरस्य कृते अधिकम् उष्णं यथा न स्यात्, यथा तस्य सुखं स्यात्, तथैव उष्णतायाः प्रसारणम् इति किञ्चित् कष्टं किल। एवमेव पवनस्य वहनकार्यमपि तथा भवेत् यथा तारकासुरस्य उद्यानेषु पुष्पाणि न पतेयुः इति कियत् क्लिष्टकरं कार्यम्। अतः देवाः सर्वे एतादृशं कष्टं सोढुम् असहमानाः कं प्रार्थितवन्तः। प्रार्थनायाः फलं किम् इति प्रथमभागे पश्यामः। आगच्छन्तु। जगतः योनिः अयोनिश्च भवान्, जगतः अन्तः निरन्तकः अपि भवानेव। जगतः आदिः अनादिश्च भवान्, जगतः ईशः निरीश्वरश्च। त्वमेव हव्यं होता च भोज्यं भोक्ता च शाश्वतः, वेद्यं च वेदिता च असि, ध्याता ध्येयं च यत्परम्। भवतां हृदयङ्गमाः यथार्थाः स्तुतिः श्रुत्वा सन्तुष्टोऽस्मि। सर्वेषां प्रभावशालिनां देवानां स्वागतम्। हिमक्लिष्टप्रकाशानि इव क्षीणद्युतिमुखानि किमर्थम्? वरुणस्य पाशः हतवीर्यः सर्पः इव कथम्? कुबेरस्य बाहुः कीदृशं पराभवं कथयति? यमः कान्तिहीनेन स्वदण्डेन भूमिं विलिखन् स्थितः। आदित्यानां प्रकाशः चित्रन्यस्तः इव कथं सञ्जातः? किं बलवत्तरैः शत्रुभिः प्रतिष्ठाभङ्गाः कृताः? वत्साः सर्वे अत्र असमागताः। मया सृष्टानां लोकानां रक्षणं भवद्भिः एव क्रियते इत्यतः का समस्या आपतिता? यथा भगवता उक्तं तथैव अभवत्। अस्माकम् अधिकारपरे शत्रुभिः आक्षिप्तः। भवान् तु प्रतिपुरुषं प्रवेशितस्वरूपः, कथं न ज्ञास्यसि?
भवता लब्धेन वरेण तारकाख्य महासुरः लोकानाम् उपद्रवाय उत्थितः। सूर्य चंद्र वायु समुद्रेन्द्र प्रभृतयः तस्य प्रीत्यर्थं कार्यं कुर्वन्ति स्म। एवम् आराध्यमानो अपि सः भुवनत्रयं पीडयति। दुर्जनः उपकारेण न शम्ये, अपकारः एव अपेक्षितः। नन्दनद्रुमान् पातयति सः। बन्दीकृताः अप्सरसः तं चामरैः बाष्पशीतलवर्षिभिः च वीजयन्ति। मेरुशृङ्गाणि उत्पाट्य स्वस्य कृते पर्वताः कल्पिताः। मन्दाकिन्यां जलम् एव शिष्टम्। स्वर्णकमलानि सर्वाणि स्वदीर्घिकासु आरोपितानि। यज्ञेषु यदा हुतं तत्सर्वम् अग्निमुखात् सः आक्षिप्य गृह्णाति। उच्चैश्रवः अपि तेन हृतः। उपायाः सर्वे निष्फलाः भवति। हरेः चक्रमपि तस्य कण्ठे उरोभूषणमिव। अतः विभो तस्य शान्तये एकं सेनान्यम् इच्छामः। कश्चित् कालः प्रतीक्ष्यताम्। सेनानीरूपस्य भवतः मनोरथस्य सिद्धिम् अहं न कर्तुं शक्तः। स्वयं वर्धितस्य विषवृक्षस्यापि छेदनं यथा न युक्तं तथा आत्मना दत्तस्य वरस्य निष्फलत्वम् असाम्प्रतम्। नीलकण्ठस्य अंशः एव एतम् अभिभवितुं समर्थः भवेत्। अतः भवन्तः कथमपि उमया शिवस्य मनः आकर्षयन्तु। तयोः पुत्रः एव तारकासुरं हनिष्यति। चतुर्मुख ब्रह्मा तु इन्द्रम् उक्तवान् शिवस्य पुत्रः एव तारकासुरस्य वधं करिष्यति इति। परन्तु शिवः इदानीं कुत्र किं करोति इति जानन्ति वा? दक्षप्रजापतिना कृतेन शिवस्य अपमानेन दुःखिता सतीदेवी देहत्यागं कृतवती इति पौराणिकी कथा। सतीदेवीं विना विरक्तः परमेश्वरः तपः कर्तुम् आरब्धवान्। ध्यायतः परमेश्वरस्य तपोभङ्गः को वा कर्तुं शक्तः? कथं वा कर्तुं शक्तः? इन्द्रः कथम् एतत् कार्यं परिसमापयति इति पश्यामः। आगच्छन्तु। सर्वे स्वस्थानं गतवन्तः। कार्यसंसिद्धिः कन्दर्पेण एव भवेत्। भवतः आसनसमीपे उपवेष्टुम् आज्ञा एव मम भाग्यम्। लोकेषु किं करणीयम् इति आज्ञापयतु। विशिष्टतया तत् कार्यं समापयितुम् इच्छामि। केन इन्द्रपदविकाङ्क्षिणा पुंसा दीर्घैः तपोभिः भवतः मनसि ईर्ष्या उत्पादिता? तम् अहं मम कार्मुकस्य लक्ष्यं सम्भावयामि। सुन्दरीणां भूचतुरैः कटाक्षैः तस्य तपोभङ्गः भवेदेव। मया प्रेषितायाः नार्याः चारित्वं को वा परिहर्तुं शक्नोति? मम साहाय्यार्थं वसन्तर्तुं लब्ध्वा पिनाकपाणेः अपि धैर्यच्युतिं कुर्याम्। भवतः आज्ञां प्रतीक्षे। सखे मम आयुधद्वयं कुलिशं भवांश्च। तपोवीरमहत्सु वज्रं कुण्ठितं भवति, परन्तु भवतः अस्त्रं सर्वतोगामि साधकञ्च। भवतः बलं वेद्मि, अत एव मत्तुल्यं त्वा गुरूणि कार्ये नियोक्ष्ये। त्वया अस्माकं कार्यम् अङ्गीकृतप्रायमेव। देवाः सर्वे शत्रुजयार्थं हरस्य वीर्यप्रभवं सेनापतिं कामयन्ति। सः भवः नियमितचित्तः।
तव एकबाणस्य निपातेनैव विचलितः भवितुमर्हति। अतः भवाय पार्वतीं दोषयितुं यतस्व। हिमाद्रेः तनूजा एव शिवस्य वीर्यं स्वीकर्तुं समर्था इति ब्रह्मणा उपदिष्टम्। पार्वती इदानीं पितुः शासनात् तपश्चरन्तं रुद्रं सेवते। अतः कार्यसिद्ध्यर्थं गच्छ, देवकार्यं कुरु। त्रयाणां लोकानां रक्षणार्थं क्रियमाणं कार्यम् अतिहिंसं न भवति। तव वीर्यं स्पृहणीयम्। हे मन्मथ, वसन्तं साहाय्यार्थं स्वीकुरु। तथा पिनाकपाणेः तपोभङ्गः नाम महत्कार्यं राज्ञः प्रीत्यर्थं मन्मथः स्वीकृतवान्। परन्तु तपसि निमग्नस्य शिवस्य दर्शनेन एव सः भयभीतः जातः। किमर्थम् इति चेत् तपोवनस्य पक्षिणः अपि शिवस्य तपोभङ्गः न भवेत् इति तूष्णं तिष्ठन्ति। वृक्षस्य पत्राणि वा तृणानि च न विचलन्ति। नन्दी तपसि विघ्नः नैव भवेत् इति तत्रैव तिष्ठति। तर्हि मन्मथः किं वा कुर्यात्, कार्यं कथं साधयति इति पश्यामः। आगच्छन्तु।
पुष्पचापः स्वकार्यसिद्धिं पुनराशंसे पुष्पचापः स्वकार्यसिद्धिं पुनराशंसे हरस्तु किञ्चित् परिलुप्तधैर्यः चन्द्रोदयारम्भ इवाम्बुशशिः उमामुखे बिम्बफलादरोष्टे व्यापारयामास विलोचनानि अथेन्द्रियक्षोभम् अयुग्मनेत्र पुनर्वशित्वात् बलवन्निगृह्य हेतुं स्वचेतो विकृतेति दृक्षुः दिशामुपान्तेषु ससर्ज दृष्टिं दिशामुपान्तेषु ससर्ज दृष्टिं दिशामुपान्तेषु ससर्ज दृष्टिम् कुपितः शिवः अन्यत्र गच्छति। पार्वती अपि तपसा एव शिवः आराधनीयः इति तपश्चरणम् आचरति। आकृष्टस्य शिवस्य विवाहः पार्वत्या सह भवति। तदनन्तरं षण्मुखस्यापि जननं भवति इति कुमारसम्भवकथा। नमो नमः।
समीचीनम्, उत्तमं प्रदर्शनम्। SBS छात्राः बहु रमणीयमासीत्। धन्यवादः। इदानीं क्रीडासमयः। कार्यक्रमस्य अन्ते प्रतिदिनं प्रश्नमञ्चः भविष्यति। प्रश्नमञ्चं क्विज़िस् इति ऐप् माध्यमे क्रीडामः। अत्र स्लैड् मध्ये प्रश्नमञ्चस्य केचन विषयाः सन्ति, तान् अधिकृत्य क्रीडन्तु। ह्यस्तनप्रश्नमञ्चस्य विजेताः के इति पश्यामः। प्रश्नमञ्चस्य विजेताः अभिनन्दनानि। सर्वे विजेताः saptaha2021@gmail.com ईमेल् प्रति सन्देशम् एकं प्रेषयन्तु। इदानीं स्क्रीन् मध्ये अद्यतनप्रश्नमञ्चस्य लिङ्क्, पास्कोड् च प्रदर्शयामि। सावधानेन पश्यन्तु। Please use a valid name or your email ID for better communication. Please attempt the quiz once per person. Final result will consider only your first attempt. इदानीम् अद्यतनकार्यक्रमस्य समापनं भवति। श्वः अपि सिंहपुरसमये 6:30 कार्यक्रमस्य आरम्भं भवति। अनेकाः रुचिकराः कार्यक्रमाः भवन्ति। निश्चयेन आगच्छन्तु। इदानीम् ऐक्यमन्त्रं गायामः। यं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन् इति बौद्धजैनाः सच्छ्री अकालेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः। धन्यवादः। पुनर्मिलामः। जयतु संस्कृतं, जयतु मनुकुलम्।